सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरून् अधिगतार्थांश्च निरन्तरमहं भजे। तानि अङ्गानि द्विविधानि सन्निपत्योपकारकाणि आरादुपकारकाणि च इति. அந்த அங்கங்கள் அதாவது ஸ்ருதிலிங்க வாக்கிய பிரகரண ஸ்தான சமாக்கியாக்கியேன ஷட்விதேன பிரமாணேன யானி அங்கானி அவகதானி தானி द्विविधानि. एतावत्पर्यन्तं श्रुतिलिङ्गादि षट्प्रमाणानि अङ्गताबोधकानि प्रतिपादितानि. एतैः अङ्गताबोधकप्रमाणैः किं ज्ञायते? अङ्गानां विषये ज्ञानं भवति. तानि अङ्गानि द्विविधानि सन्निपत्योपकारकाणि आरादुपकारकाणि च इति. यान्यङ्गानि सन्निपत्योपकारकाणि इत्यस्य निरूपणं विवरणं क्रियते. यान्यङ्गानि साक्षात् परम्परया वा प्रधानयागशरीरं निष्पाद्य तद्वारा तदुत्पत्त्यपूर्व उपयोगीनि तानि सन्निपत्योपकारकाणि यथा व्रीह्यादिद्रव्याणि तत्संयुक्त अवहनन प्रोक्षणादीनि अग्न्यादिदेवता तत्संयुक्त याज्यानुवाक्या वचनादीनि च. अत्र पश्यतु, यानि अङ्गानि कानिचन अङ्गानि एवं विधानि भवन्ति. साक्षात् परम्परया वा प्रधानयागशरीरं निष्पादयन्ति. प्रधानयागशरीरं नाम यागस्वरूपम् इत्यर्थः. यागः नाम कः? देवतोद्देशेन द्रव्यत्यागः यागः. तर्हि इदानीं पश्यतु, व्रीहि इति यद् अङ्गं तद् द्रव्यं किल. व्रीहि इति द्रव्यं स्वीक्रियते चेदेव पुरोडाशरूपं यागीय वास्तविकं द्रव्यम् उत्पादयितुं शक्यते. तथा च साक्षात् परम्परया व्रीहिद्रव्यं यागशरीरं यागस्वरूपं निष्पादयति. कुतः? द्रव्यत्यागार्थं द्रव्यम् अपेक्षितं. द्रव्यं नास्ति चेत् यागः एव न उत्पद्यते. यागः नाम द्रव्यं देवता च. देवतोद्देशेन द्रव्यत्यागः खलु यागः. तर्हि यागशरीरे यागस्वरूपे किमस्ति? द्रव्यमस्ति, देवता च वर्तते. द्रव्यं पुरोडाशः इति चिन्तयामः. पुरोडाशद्रव्यस्य परम्परया व्रीहिः कारणं. तर्हि व्रीहिः नास्ति चेत् पुरोडाशे एव न उत्पद्यते. पुरोडाशः नास्ति चेत् यागमेव न यागस्वरूपमेव न उत्पाद्यते. तथा च व्रीह्यादिद्रव्याणि एवं तादृशयागस्वरूपनिष्पादकं, निष्पादकं नाम उत्पादकम् इत्यर्थः. यागस्वरूप उत्पादकम् इति यद् व्रीहिद्रव्यं तस्मिन् व्रीहिद्रव्ये यद् प्रोक्षणम् अवहननम् इत्यादिकं सर्वं विधीयते. व्रीहीणाम् अङ्गं प्रोक्षणम् अवहननं पेषणं श्रपणं. श्रपणं नाम तत्र व्रीहीणां पेषणं कृत्वा पिष्टस्य जलमिश्रणं कृत्वा कपाले क्वथितकपाले, कपालः सम्यक् उष्णो भवति, तस्मिन् कपाले स्थापयित्वा तदुपरि अङ्गारस्थापनम् इति रीत्या यत् पाकः सम्पाद्यते सः पाकः श्रपणम् इति नाम्ना उच्यते. अवगतं वा? इदं सर्वमपि साक्षात् यागस्वरूप उत्पादनार्थम् उपकारकम्. साक्षात् यागस्वरूपम् उत्पाद्य तद्वारा तदुत्पत्त्यपूर्व यागोत्पत्त्यपूर्वस्य उपयोगी यत् तत्सर्वमपि सन्निपत्योपकारकम् इति उच्यते. पश्यतु, यान्यङ्गानि साक्षात् परम्परया वा, साक्षादपि भवतु परम्परया वा भवतु, प्रधानयागशरीरं यागस्वरूपमित्यर्थः तद् निष्पाद्य तद्वारा यागस्वरूप उत्पादनद्वारा तदुत्पत्त्यपूर्व यागोत्पत्त्यपूर्व उपयोगीनि कारणीभूतानि तानि सन्निपत्योपकारकाणि. उदाहरणं यथा व्रीह्यादिद्रव्याणि तत्संयुक्त नाम व्रीहिसंयुक्ततया यद्विहितम् अवहनन प्रोक्षणादीनि च इति. अनन्तरम् अग्न्यादिदेवता. देवता नास्ति चेदपि यागः न सिद्धो भवति. केवलं द्रव्यमस्ति, देवतायै दातव्यं किल. देवतोद्देशेन द्रव्यत्यागः खलु यागः. तर्हि देवता अपि
सन्निपत्योपकारकः यागस्य सन्निपत्योपकारिका भवति देवता अग्न्यादिदेवता तत्संयुक्त याज्यानुवाक्या वचनानि मन्त्रः तद्देवता प्रकाशनार्थं देवता संस्कारार्थं व्रीहि संस्कारार्थं यथा प्रोक्षणम् अवहरणं तथा देवतायाः स्मरणरूपः संस्कारः जायते तादृश संस्कारार्थं याज्यामन्त्रः पुरोनुवाक्यामन्त्रः इति मन्त्रयुगलं वर्तते तत्सर्वमपि सन्निपत्योपकारकम् इति उच्यते अत्र कथं सन्निपत्योपकारकत्वम् इति मया इदानीम् उक्तं तत् ग्रन्थे इदानीम् उच्यते प्रोक्षणादेः व्रीहिगत अतिशयद्वारा एकं व्रीहिषु अतिशयं जनयति अतिशयः नाम अदृष्टविशेषः व्रीहिषु प्रोक्षणेन कश्चन संस्कारविशेषः यः संस्कारः द्रष्टुं न शक्यते तादृशसंस्कारः जायते प्रोक्षणेन अवहरणेन तु तुषविमोकः तद् द्रष्टुं शक्यते तुषविमोकरूपः संस्कारः व्रीहिषु जायते अवहरणसंस्कारेण तुषविमोकः दृष्टं प्रयोजनं लभ्यते किन्तु प्रोक्षणेन तथा दृष्टं न ज्ञातुं शक्यते किं तर्हि ज्ञायते अतिशयः कश्चन अतिशयः अस्ति इत्येव अङ्गीकृत्य गन्तव्यं प्रोक्षणादेः व्रीहिगत अतिशयद्वारा अवहननादेः तुषविमोकादिरूपदृष्टद्वारा तुषविमोकादिरूपदृष्टद्वारा उपयोगः भवति उपकारः जायते व्रीह्यादीनां पिष्टद्वारा व्रीहिः किमस्ति तत् पिष्टद्वारा भवति व्रीह्यादीनां पिष्टद्वारा पुरोडाशनिष्पादकत्वं पुरोडाश उत्पादकत्वं वर्तते तद्वारा यागशरीर तदुत्पत्त्यपूर्व हेतुत्वञ्च उपयोगित्वमिति मम पाठः तदुत्पत्त्यपूर्व हेतुत्वमिति अन्यः पाठः वर्तते अस्तु तद्वारा यागशरीर तदुत्पत्त्यपूर्व उपयोगित्वञ्च जातं वा याज्यानुवाक्यादेः कथं सन्निपत्योपकारकत्वं याज्यानुवाक्यादेः देवता संस्कारद्वारा तदुत्पत्त्यपूर्व उपयोगित्वं देवता संस्कारः याज्या पुराणवाक्यमन्त्राभ्यां भवति यागस्य देवतोद्देशेन द्रव्यत्यागरूपत्वात् द्रव्यदेवते हि यागस्वरूपम् इति सिद्धान्ताच्च तथा च यागस्वरूपोत्पादकम् इति यद्यदङ्गं तत्सर्वं सन्निपत्योपकारकम् इति वक्तव्यं यागस्वरूपं नाम देवतोद्देशेन द्रव्यत्यागः साक्षात् परम्पराया वा यद् अङ्गम् अनुष्ठीयते तदङ्गं यागस्वरूप अन्तर्गतस्य उपकारं करोति वा इति द्रष्टव्यम् इदानीं प्रोक्षणमस्ति प्रोक्षणं कस्य व्रीहीणां व्रीहिः किमर्थं पुरोडाशार्थं पुरोडाशः यागस्वरूपम् उत्पादयति तर्हि प्रोक्षणं सन्निपत्योपकारकम् अवहरणम् एवमेव केवलव्रीहिणा पुरोडाशनिर्माणं न भवति तण्डुलापेक्षा वर्तते तण्डुलार्थम् अवहरणं विधीयते तर्हि अवहरणद्वारा तण्डुलप्राप्तिः तण्डुलस्य पेषणं पिष्टस्य पुरोडाशः पुरोडाशस्य यागस्वरूपोत्पादकत्वम् इति परम्परया सन्निपत्योपकारकत्वं व्रीहीणां वर्तते प्रोक्षणस्य वर्तते अवघातस्य वर्तते इति बहूनां वर्तते इदं सर्वमपि सन्निपत्योपकारकं तथा च यागस्वरूपोत्पादकं यत् तत्र परम्परया साक्षाद्वा सम्बद्धं चेत् सन्निपत्योपकारकम् एतान्येव सामवायिकानि इति उच्यन्ते एतानि सन्निपत्योपकारकानि तेषाम् अन्यत् नाम सामवायिकम् इति नाम अतः सामवायिकानि इति उच्यन्ते समवायेन समवायः नाम यागस्वरूपे समवायः नाम तार्किकसमवायः तथा स्वीकर्तव्यः इति निर्बन्धो नास्ति सामवायिकानि नाम यागस्वरूपे एव अन्तः स्थित्वा उपकारं कुर्वन्ति इति सामवायिकानि आत्मसमवेत अदृष्ट अपूर्वजनकानि आरादुपकारकाणि यथा प्रयाज आज्यभाग अनुयाजादीनि प्रयाजः आज्यभागः अनुयाजः इत्यादि यागाः अङ्गयागाः वर्तन्ते एतानि अङ्गानि यागस्वरूप नाम प्रयाजः न अनुष्ठीयते चेत् प्रधानयागः अनुष्ठातुं न शक्यते इति न तथा नास्ति प्रयाजः पूर्वं क्रियते दर्शपूर्णमासयागः आग्नेयः अनन्तरं क्रियते प्रयाजम् अननुष्ठायापि प्रधानं कर्तुं शक्यते नाम शक्तिरस्ति
कर्तव्यं वा न वा इत्यन्यः अवगतं वा पश्यतु इदानीं भवद्भिः ज्ञाते उदाहरणे वदामः शिवपूजा इति किञ्चित् कर्म पूजा नाम का का पूजा इति उच्यते किल तत्र किं प्रधानं प्रदोषपूजा इति उच्यते प्रदोषपूजायां किं प्रधानम् अभिषेकः वा अस्तु अभिषेकः प्रधानम् इति चिन्तनया गच्छामः अभिषेकः प्रधानम् इति चिन्तनया वयं गच्छामः अभिषेकः प्रधानम् इति चिन्तनया वयं गच्छामः नाम अभिषेकः प्रधानं भवति वा सामान्यतः पूजा नाम अभिषेकः अङ्गं नास्ति वा पूजायाम् अङ्गं प्रधानं किं देवः न पूजा पूजा इति कर्म प्रधानकर्म इति चिन्तयामः पूजायां बहु अन्तर्भवति सङ्कल्पः आरभ्यते आचमनात् आरभ्यते आचमनं सङ्कल्प प्राणायामः सङ्कल्पः ध्यानम् आवाहनम् आसनं तत्र मध्ये स्नानं भवति तत्र अभिषेकः भवति इति षोडश उपचाराः क्रियन्ते देवार्थं तत्र षोडशान् अपि मिलित्वा पूजा इति उच्यते वा तत्र क्लेशः चिन्तनीयं पूजा नाम का मया चिन्त्यते तत् समर्पणं क्रियते खलु आत्मनः सर्वं समाप्य शरणागतिः क्रियते खलु अन्ते सः पदार्थः प्रधानः भवेत् तदर्थम् इदं सर्वम् उपकारकम् इति वा भवेत् फलं किं पूजायाः फलं तद्भवतु पूजा इति कर्म यद्वर्तते तद् फलार्थम् इति चिन्तयामः तत् पूजा इति कर्मणि किं प्रधानम् इति चिन्तयामि अस्तु अभिषेकः प्रधानम् इति विभावयामः इदानीं तु तथा चिन्तनं भवतु अभिषेकः प्रधानम् इति चिन्तयामः अभिषेकाख्यं कर्म इत्येव चिन्तयामः पूजा इति शब्दः मास्तु पूजा इति किमर्थं शब्दः अभिषेक शिव रुद्राभिषेकः प्रदोषे क्रियते इति एकं कर्म तत्र अभिषेके अभिषेकः नाम कः पदार्थः भगवत्कर्मक सेचनानुकूलव्यापारः यथा देवतोद्देशेन द्रव्यत्यागः यागः इदानीं भगवद्विग्रह अथवा लिङ्गकर्मक नाम लिङ्गम् अथवा विग्रहः तत्र कर्म भवति लिङ्गम् अभिषिञ्चति इति चिन्तयामः शिवम् अभिषिञ्चति तैलेन इत्यादिना एवं शब्दप्रयोगः साधुः किल तर्हि अभिषेकः नाम सेचनानुकूलव्यापारः नाम कश्चन द्रवपदार्थः कठिनो वा पदार्थः एवं सिच्यते चिन्तयामः इदानीं तत्र किं यद्द्रव्यम् उपयुज्य अभिषेकः क्रियते तस्य द्रव्यस्य यः कश्चन संस्कारः चेत् सः सन्निपत्योपकारकः यथा इदानीं पञ्चामृतेन अभिषेकं सः करोति इति चिन्तयामः पञ्चामृते किं किम् अन्तर्भूतं फलम् अवश्यं वर्तते मधु वर्तते वा मधु फलम् इत्यादि घृतम् इत्यादिकं वर्तते इति चिन्तयामः इदानीं फलस्य कर्तनं परम्परया नाम फलं पञ्चामृतस्य अभिषेकः नाम सेचनानुकूलव्यापारः सेचनं नाम कस्यचित् द्रव्यस्य अपेक्षितं तर्हि द्रव्यं तत्र वर्तते तच्च द्रव्यं फलरूपम् इति चिन्तयामश्चेत् फलस्य कर्तनं परम्परया संस्कारं भवति फलस्य प्रोक्षणं वा फलस्य कर्तनं वा एवं फलस्य अन्यद्रव्येन मध्वादिना मिश्रणं वा किमपि भवतु तत्सर्वं सन्निपत्योपकारकं भवति किन्तु सङ्कल्पः क्रियते चेदेव अभिषेकः पञ्चामृतेन कर्तुं शक्यते इति अस्ति वा कश्चन सङ्कल्पं त्यक्त्वापि सः लिङ्गम् अभितः पञ्चामृतं सेचितुं शक्नोति खलु शक्नोति वा न वा शक्नोति सङ्कल्पः किन्तु क्रियते तथा च किं सङ्कल्पः साक्षात् अभिषेकस्वरूपेण अन्तर्भूतम् अभिषेकस्वरूपे सङ्कल्पः वा आचमनं वा मंत्र उच्चारणं वा साक्षात् न अन्तर्भूतं किन्तु कंचन विशेषं जनयति तत् आरादुपकारकम् इति उच्यते अवगतं वा स्वरूपे अन्तर्भूतं साक्षात् परम्परया वा इति चेत् सन्निपत्योपकारकः
तद्वदेव अत्र चिन्तयतु प्रयाजानुष्ठानं न क्रियते चेदपि दर्शपूर्णमासयागः कर्तुं शक्यते कर्तव्यं वा न वा इति अन्यो विषयः शक्यते इत्येव सङ्कल्पं विना अभिषेकः कर्तुं शक्यते वा न वा अन्यो विषयः किन्तु क्रियते किल एवमेव उत्तराङ्गं चिन्तयतु अभिषेकं समाप्य भवान् अभिषेक तथैव न त्यजति अर्चनादिकमपि करोति किल अर्चनस्य अभिषेकस्य च सम्बन्धः अस्ति वा न अभिषेकं विना अर्चनम् आरब्धुं शक्यते किल किन्तु अभिषेकः यदि प्रधानकर्म तेन न त्यज्यते तत् समाप्य प्रदक्षिणनमस्कारपर्यन्तं भवान् करोति किल अनन्तरं किं वेदादि ऋग् इदं करोति गानं करोति कदाचित् सर्वं करोति इति चेत् तर्हि इदं सर्वम् उत्तराङ्गम् एतद्विनापि अभिषेकः सम्भवति समाप्तः खलु अभिषेकः अनन्तरमेव खलु क्रियते तर्हि पूर्वाङ्गम् उत्तराङ्गम् आरादुपकारकं यद्विनापि अभिषेकः सम्भवति यद्विनापि प्रधानं सम्भवति यागस्वरूपं सम्भवति तत्सर्वम् आरादुपकारकम् इति उच्यते यथा प्रयाज आज्यभागादि आत्मसमवेत अपूर्वजनकानि तर्हि प्रयाजः केवलम् अदृष्टविधया एव उपकारं करोति दृष्टविधया उपकारं न करोति प्रोक्षणम् अदृष्टविधया उपकारं करोति किन्तु तत् द्रव्ये दृष्टविधया यद् उपकरोति द्रव्यं तत्र सम्बद्धं भवति अवगतं वा प्रोक्षणम् अदृष्टविधया उपकारं करोति किन्तु नाम अदृष्टं जनयति किन्तु द्रव्ये उत्पादयति द्रव्ये खलु तद् दृष्टम् उत्पद्यते तद्द्रव्यं यागे उपयुज्यते इति कृत्वा तत् सन्निपत्योपकारकं जातम् आत्मसमवेत इति अत्र आगच्छति आत्मसमवेत अपूर्वजनकानि आरादुपकारकाणि यथा प्रयाज आज्यभाग अनुयाजादीनि एतानि द्रव्यगतं देवतागतं वा संस्कारं न जनयन्ति पश्यतु सङ्कल्पः फले वा फलं नाम इदं फलम् अथवा मध्वादिद्रव्ये वा अथवा देवतायां वा किञ्चित् न उत्पादयति किन्तु आत्मगतम् अदृष्टं जनयन्ति इति आरादुपकारकाणि जातं तत्र सामान्यतः कर्म द्विविधम् अर्थकर्म गुणकर्म चेति अर्थकर्म गुणकर्म इति कर्म द्विविधं तत्र आत्मगत अपूर्वजनकं कर्म अर्थकर्म यथा अग्निहोत्र दर्शपूर्णमास प्रयाजादिकम् इतः परं सन्निपत्योपकारकम् आरादुपकारकम् इति द्वैविध्यम् उक्त्वा पुनः कर्म द्विविधम् अर्थकर्म गुणकर्म इति प्रकारान्तरेण भेदः आत्मगत अपूर्वजनकं कर्म अर्थकर्म आत्मनि अदृष्टम् अपूर्वं पुण्यम् उत्पादयति किम् अग्निहोत्र दर्शपूर्णमास प्रयाजादिकमपि अग्निहोत्रः दर्शपूर्णमासं प्रधानं प्रयाजादिकम् अङ्गं किन्तु आत्मनि एव अदृष्टं जनयति अपूर्वं जनयति गुणकर्म संस्कारजनकं गुणकर्म नाम किं तत् संस्कारं जनयति प्रोक्षणम् अवहननम् इत्यादिकं गुणकर्म इति उच्यते तच्च द्विविधं गुणकर्म पुनः द्विविधम् अर्थकर्म गुणकर्म इति द्विविधं तत्र गुणकर्म पुनः द्विविधं किमिति उपयुक्तसंस्कारकम् उपयोक्ष्यमाणसंस्कारकं चेति किम् उपयुक्तसंस्कारकं नाम उपयुक्तस्य आकीर्णकरस्य द्रव्यस्य विहितदेशे प्रक्षेपः प्रतिपत्तिः इति लक्षणात् यथा इडाभक्षण कृष्णविषाणाप्रासन चतुरवत्त होमादिकं किञ्चित् द्रव्यम् उपयुक्तम् उदाहरणार्थं भवान् पूजां करोति इति चिन्तयामः पूर्वेद्युः अपि पूजां कृतवान् किल तत्र मालां समर्पितवान् सा माला इदानीम् अग्रिमदिने पूजार्थं यदा आरभ्यते तदानीं सा माला अस्ति तां मालां किं करोति पूर्वेद्युः उपयुक्तायाः मालायाः किं क्रियते विसर्जनं नाम किम् एवं भगवत् सकाशात् स्वीकरणं स्वीकृत्य कुत्र स्थाप्यते बहिः नाम कुत्र वृक्षस्य अधः किमर्थं बहिः यत्र कुत्रचित् स्थापयितुं शक्यते किल भवतु निर्माल्यपात्रे इति किमर्थं निर्माल्यपात्रे उपयुक्त पूर्वेद्युः उपयुक्त पुष्पमालायाः विसर्जनम् इति किमर्थं तद् भूमौ अपि स्थापयितुं शक्यते किल
तत्र पूजार्थं क्लेशं जनयति पूर्वेभ्यः उपयुक्तमाला तद् भूमौ स्थापयितुं कः क्लेशः द्वारे स्थापयितुं शक्यते द्वारे यत्र जनाः अन्तः प्रविशन्ति तत्र स्थापयितुं शक्यते किल तत्रैव भूमौ कुतः न क्रियते इति चेत् तत्र कश्चन संस्कारः वर्तते तत् विहितदेशे प्रक्षेपः इति उच्यते यत्र विहितं विधानं विधिः कुत्र स्थापनीयं पादस्पर्शः यादृशप्रदेशे न भवति तादृशप्रदेशे सः प्रदेशः क्वचित् निर्माल्यपात्रं भवति क्वचित् वृक्षस्य अधोभागः भवति वृक्षस्य अधोभागेपि जनानां सञ्चारः वर्तते चेत् तत्र न वयं स्थापयामः अन्यत्र कुत्रचित् स्थापयामः इति उपयुक्तस्यापि संस्कारः उपयोगः समाप्तः किल इति न त्यक्तुं शक्यते तद् विहितदेशे प्रक्षेपः आकीर्णकरः नाम अस्य उपयोगः नास्ति इदानीम् उपयुज्य समाप्तम् उपयोगेन समाप्तस्य वस्तुनः नाम यस्य वस्तुनः उपयोगः समाप्तः तस्य विहितदेशे स्थापनम् इति उपयुक्तसंस्कारः इति एकः प्रभेदः अनन्तरम् उपयोक्ष्यमाणसंस्कारः उपयोक्ष्यमाणसंस्कारः नाम इतः परं तस्य उपयोगो भविष्यति तस्य संस्कारः उपयोक्ष्यमाणसंस्कारः यथा पश्यतु इदानीं फलस्य प्रोक्षणं क्रियते किल फलस्य वा दुग्धस्य वा यस्य अभिषेकार्थम् उपयोगः भविष्यति तस्य प्रोक्षणं क्रियते वा न वा किमर्थं कश्चन संस्कारः जायते फलस्य कर्तनं विना तथैव कर्तनम् अकृत्वा अपि पञ्चामृतं कर्तुं शक्यते किल पूर्णं फलम् उपयुज्य पञ्चामृतं कर्तुं शक्यते किन्तु न क्रियते किमर्थम् उपयोक्ष्यमाणस्य फलस्य कश्चन संस्कारः कर्तनादिरूपः भवति इति उपयोक्ष्यमाणसंस्कारः तत्र उपयुक्तसंस्कारकं प्रतिपत्तिकर्म उपयुक्तस्य संस्कारः प्रतिपत्ति इति नाम्ना उच्यते उपयुक्तसंस्कारकं प्रतिपत्तिकर्म तस्य स्वरूपं किम् उपयुक्तस्य आकीर्णकरस्य द्रव्यस्य आकीर्णकरं नाम तस्य उपयोगः कः इति न ज्ञायते इदानीं वेस्ट् तिष्ठति आकीर्णकरं तस्य द्रव्यस्य विहितदेशे प्रक्षेपः प्रतिपत्ति इति लक्षणं तस्य त्रीणि उदाहरणानि यथा इडाभक्षण मया तु सामान्यपूजायाम् उदाहरणं दत्तं यज्ञे यागे कुत्र इति त्रीणि उदाहरणानि इडाभक्षणं कृष्णविषाणाप्रासनं चतुरवत्तहोमः इति त्रीणि उदाहरणानि अत्र सन्ति त्रयाणाम् उदाहरणानां विषये बहु वक्तव्यं ग्रन्थे अपि बहु अस्ति तद् श्वः पठामः सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरून् अधिगतार्थांश्च निरन्तरम् यूनिट् टेस्ट् लेखनी